ॐ श्रीगुरुभ्यो नमः। ॐ श्रीमात्रे नमः। हरिः ॐ। अथ श्रीश्यामला अष्टोत्तरशतनामस्तोत्रम्। मातङ्गी विजया श्यामा सचिवेशी सुखप्रिया नीपप्रिया कदम्बेशी मदघूर्णितलोचना भक्तानुरक्ता मन्त्रेशी पुष्पिणी मन्त्रिणी शिवा कलावती रक्तवस्त्राभिरामा च सुमध्यमा त्रिकोणमध्यनिलया चारुचन्द्रावतंसिनी रहः पूज्या रहकेली योनिरूपा महेश्वरी भगप्रिया भगाराध्या सुभगा भगमालिनी रतिप्रिया चतुर्बाहुः सुवेणी चारुहासिनी मधुप्रिया श्रीजननी सर्वाणी च शिवात्मिका राज्यलक्ष्मी प्रदा नित्या नीपोद्याननिवासिनी वीणावती कम्बुकण्ठी कामेशी यज्ञरूपिणी सङ्गीतरसिका नादप्रिया नीलोत्पलद्युतिः मतङ्गतनया लक्ष्मीः व्यापिनी सर्वरञ्जनी दिव्यचन्दनदिग्धाङ्गी यावकार्द्रपदाम्बुजा कस्तूरीतिलका शुभ्रुर्बिम्बोष्ठी च मदालसा विद्याराज्ञी भगवती सुधापानानुमोदिनी शङ्खताटङ्किनी गुह्या योषित्पुरुषमोहिनी किङ्किरीभूतगीर्वाणी कौलिन्यक्षररूपिणी विद्युत्कपोलफलिका मुक्तारत्नविभूषिता सुनासातनुमध्या च श्रीविद्या भुवनेश्वरी पृथुस्तनी ब्रह्मविद्या सुधासागरवासिनी गुह्यविद्या नवद्याङ्गी यन्त्रिणी रतिलोलुपा त्रैलोक्यसुन्दरी रम्या स्रग्विणी कीरधारिणी आत्मैक्यसुमुखी भूतजगदाह्लादकारिणी कल्पातीता कुण्डलिनी कलाधारा मनस्विनी अचिन्त्यानन्तविभवा रत्नसिंहासनेश्वरी पद्मासना कामकला स्वयंभूकुसुमप्रिया कल्याणी नित्यपुष्पा च शाम्भवी वरदायिनी सर्वविद्याप्रदा वाच्या गुह्योपनिषदुत्तमा नृपवस्यकरी भोक्त्री जगत्प्रत्यक्षसाक्षिणी ब्रह्मविष्णुसजननी सर्वसौभाग्यदायिनी गुह्यातिगुह्यगोप्त्री च नित्यक्लिन्नामृदोद्भवा कैवल्यदात्री वसिनी सर्वसम्पत्प्रदायिनी श्यामलाया नामशतं साष्टकं पठतो वशे श्रीकीर्तिर्वाक्पटुत्वं च विद्वत्सम्माननं जयः। इति श्रीश्यामलाष्टोत्तरशतनामस्तोत्रम्। हरिः ॐ तत्सत्।